ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षोडशे पाठे आदौ तावत् तत्र टिड्ढाणै द्वयसजतघ्नैः मात्रचतयुट्ठक्नैः कैङ्कुरपः इति सूत्रस्थः विचारः अस्माभिः कृतः। तत्र सर्वप्रथमतया वक्ष्यमाण इत्यत्र कश्चन विमर्शः विहितः। नाम तत्र यः लृटः स्थाने शानचेति आदेशः भवति तस्मिन् टिद्धर्मः अथवा उगिद्धर्मः स्थानिवत्वेन न प्राप्नोति। तत्र एका तु परिभाषा कारणम् उक्तं लाश्रयमनुबन्धं नादेशानां, परन्तु ब्रूतात् इत्यादिषु ब्रुव ईट् इति आपत्तिं प्रकटय्य ततः परं तत्र पठितं यत् श्नः शानचः शित्वमपि अत्र लिङ्गं भवति। तत्र तेनापि ज्ञायते यत् क्वचित् अनुबन्धकार्ये अनल्विधौ इति निषेधः भवति इति। ततः ढान्तलक्षणङीपः उदाहरणं सौवर्णयी इति पठितं। ततः अणन्तलक्षणङीपः उदाहरणम् ऐन्द्री इति पठितम्। अञन्तात् ङीपः उदाहरणम् औत्सी इति पठितं। तदनन्तरं द्वयसच् तघ्नच् मात्रच् इति प्रत्ययान्तेभ्यः ङीपः स्त्रियाम् उदाहरणम् उरुद्वयसी उरुदग्नी उरुमात्री इति उदाहरणत्रयं पठितं। तदनन्तरं तयप्रत्ययान्तात् ङीपः उदाहरणं पञ्चतयी इति पठितं। ततः ठगन्तात् आक्षिकी इति, ततश्च ठञन्तात् लावणिकी इति पठितं। कञन्तात् ङीपः यादृशी इति उदाहरणं पठितं। ततः इत्वरी इति क्वरप् प्रत्ययान्तस्य च उदाहरणं पठितं। क्रमशः इमानि उदाहरणानि पठितानि। ततः परिभाषा एका अस्माभिः पठितुम् आरब्धा, ताच्छीलिके णे अपि इति। नाम ताच्छीलिकः णप्रत्ययः यत्र भवति तदन्तात् णप्रत्ययान्तादपि तत्र टिड्ढाणै द्वयसज इत्यत्र अणग्रहणेन एव तत्र अणप्रत्ययान्तादपि ङीप्रत्ययः भवति। तत्र सामान्यतया चुराशीलम् अस्य इति विग्रहे चुरा इति अणप्रत्ययान्तात् अपि ङीप्रत्ययः भवति इति उक्तम्। तर्हि ताच्छीलिके णेपि इति या परिभाषा वर्तते, एषा परिभाषा किं ज्ञापकसिद्धा वा न्यायसिद्धा वा अथवा कथम् इत्येतस्मिन् विषये अधुना वयम् अग्रे पठिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। ईश्वरीतो ईश्वरशब्दात् ईश्वरस्य स्त्रीति पुंयोगे ङीष्, अथवा अश्नोतेः आशुकर्मणि वर्ट् च इति वर्डन्तात् टित्वात् ङीप्, यद्वा आतो मनिन् क्वनिपश्च अन्येभ्यो दृश्यते इति क्वनिपि वनिपि च वनोरच इति ङीब्रौ। ताच्छीलिके णेपि इति तच्छीले भवस्ताच्छीलिकः तच्छीलार्थक इति यावत् तस्मिन् णप्रत्यये सति तदन्तादपि ङीप् भवति इत्यर्थः इति उच्यते।
इति उक्तम्। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं च अस्माकं क्रमे षोडशः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य प्रवृत्तः इति च उक्तम्। अधुना तावत् सप्तदशः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे अग्रे आरब्धो भवति। तत्र सप्तदशे अस्मिन् पाठे कथयति व्याख्याता, नाम अस्मिन् पाठे वयम् अग्रे पठामः यत् व्याख्याता किं कथयन् अस्ति। ज्ञापकसिद्धम् एतत्, नाम इदं ज्ञापकसिद्धं वर्तते। किं ताच्छीलिकेणे अपि, नाम स्वयं सूत्रकारेण एव एषा परिभाषा ज्ञापिता वर्तते इति। कथं ज्ञापिता वर्तते इति तु वयम् अधुना पठामः। कथयति, तथा हि शीलम् इत्यनुवृत्तौ छत्रादिभ्योऽणः इति विहिते णप्रत्यये अणकार्यं भवति। कुतः? कार्मस्ताच्छील्ये इति ज्ञापकात्। कार्मस्ताच्छील्ये इति ज्ञापकं तत्र भवति। कथं ज्ञापकं भवति इति चेत्, कार्मस्ताच्छील्ये इत्यस्य वस्तुतः अर्थः कः? तत्र कार्म इत्यत्र टिलोपाभावः निपात्यते वस्तुतः। तत्र टिलोपः सम्प्राप्तः भवति, तस्य टिलोपस्य अभावः निपात्यते। कथयति, कर्मशीलम् इति विग्रहे छत्रादित्वात् अणप्रत्यये, कर्मशीलम् अस्य इत्येतस्मिन् विग्रहे कर्मन् इति शब्दः छत्रादिगणे अन्तर्भाव्यते, तस्मात् अणप्रत्ययो भवति। एवं खलु कर्मन् कथयति, नस्तद्धिते इति टिलोपे एवं खलु कार्म इति भवति। एवं किल, नस्तद्धिते इत्यनेन टिलोपः भवति। कर्मन् इत्यत्र विद्यमानः यः अन् इति वर्तते, नान्तस्य पदस्य भस्य, नान्तस्य भस्य टेर्लोपः स्यात्, तद्धिते परतः इति अर्थः भवति कस्य? नस्तद्धिते इत्येतस्य। सम्यक्। तर्हि कर्मन् इत्यवस्थायां कर्मन् इत्यत्र यः अण् इति वर्तते तस्य लोपः भवति। सम्यक्। नाम टिलोपः भवति, कर्म आदिवृद्धिः भवति, कार्म, ततः तदेव सुप्रत्ययः, तस्य लोपः, तस्य सस्य ऋतु विसर्गसति कार्मः इति रूपं भवति। विशेष्य निघ्नताम् आश्रित्य कस्मिन्नपि लिङ्गे भवितुमर्हति इदं रूपं। कथयति, न तु अन् इति सूत्रेण अण्यण् प्रकृत्या स्यात् इत्यर्थकेन प्रकृतिभावः इति तदर्थः। एवं खलु, नाम अन् इति सूत्रेण, नाम अन् इति यत् सूत्रं वर्तते तेन अणि अन्, अन् इति सूत्रं किं कथयति? अणि परतः, नाम तत्र अण् यदा परतः भवति तदा अन् प्रकृत्या स्यात् इति उच्यते। केन? अन् इत्यनेन। सम्यक्। तदेव कथयन्नस्ति, न तु अन् इति सूत्रेण अणि अन् प्रकृत्या स्यात् इत्यर्थकेन प्रकृतिभावः इत्यर्थः इति तदर्थः। कथयति, अत्र अणि विहितस्य प्रकृतिभावस्य अणप्रत्यये परतः प्रतिषेधात् ताच्छीलिके अणप्रत्यये अणकार्यं विज्ञायते। एवं खलु, नाम पश्यन्तु, अणिविहितस्य प्रकृतिभावस्य, वस्तुतः अणि परतः
प्रकृतिभावः केन उच्यते? अन् इत्यनेन उच्यते। कः तस्य अर्थः? अणि अन् नाम अणि परतः यः अन् वर्तते तस्य प्रकृतिभावः भवति। प्रकृतिभावः स्यात्, टिलोपश्च न, टिलोपः न भवति। एवं खलु? ततः प्राक्तनपङ्क्तौ किमुक्तं? न तु अन् इति सूत्रेण अण्यण् प्रकृत्या स्यात्, नाम अणि अन् प्रकृत्या स्यात् इति अर्थकेन प्रकृतिभावः, नाम एतेन तत्र प्रकृतिभावः भवति इति न तदर्थः। कस्य अर्थः? नाम प्रकृते अणप्रत्ययः विहितः खलु, तदेव कथयति अग्रे। अत्र अणिविहितस्य प्रकृतिभावस्य अणप्रत्यये, नाम अन् इत्यनेन सूत्रेण अणिपरतः प्रकृतिभावः उच्यते। अणप्रत्यये परतः प्रतिषेधात् अणिविहितस्य प्रकृतिभावस्य अणप्रत्यये परतः प्रतिषेधात्, नाम अणप्रत्यये परतः प्रकृतिभावः न भवति। केन? अन् इत्यनेन, परन्तु अण् इति प्रत्यये परतः एव प्रकृतिभावः भवति। ताच्छीलिके अणप्रत्यये अणकार्यं विज्ञायते। अत्र भावं वदामि, नाम अत्र किं वक्तुम् इच्छति इति अहं सरलतया कथयामि। पश्यन्तु, तत्र कार्मस्ताच्छील्ये इत्यनेन सूत्रेण तत्र टिलोपः निपात्यते। कार्मस्ताच्छील्ये इत्यनेन कर्मन् अण इत्यवस्थायां तत्र आशङ्क्यते टिलोपस्य निपातनस्य अपेक्षा का? टिलोपः तदा खलु निपातनीयः यदि अत्र टिलोपः यदि अत्र प्रकृतिभावः प्राप्यमाणः स्यात्। एवं खलु? यदि अत्र प्रकृतिभावः प्राप्यमाणः स्यात्। अस्तु, प्रकृतिभावः केन अत्र प्राप्तः भवेत् इति चेत् अन् इत्यनेन सूत्रेण प्राप्तः भवेत्। कथं प्राप्तः भवेत्? तस्य अर्थः कः? अणि परतः अन् प्रकृत्या स्यात्। अत्र अणप्रत्ययः परतः अस्ति वा इति प्रश्नः जायते। इति चेत् अत्र अणप्रत्ययः एव परतः नास्ति। अत्र तु अणप्रत्ययः परतः वर्तते, यतोहि तच्छीलार्थे अणप्रत्ययः विहितः वर्तते, न तु अणप्रत्ययः विहितः वर्तते। एवं खलु? अतः प्रकृते अणप्रत्यये परतः अन् इत्यनेन प्रकृतिभावः एव न प्राप्तः। प्रकृतिभावः नाम तत्र कर्मन् इत्यत्र अन् इत्यस्य अलोपः इत्यर्थः अत्र प्रकृतिभावेन। तर्हि प्रकृतिभावः एव न प्राप्तः, तर्हि टिलोपस्य प्रकृते निपातनाय कार्मस्ताच्छील्ये इति सूत्रं किमर्थं पठनीयं? कार्मः इति टिलोपयुक्तं टिलोपसहितं रूपं किमर्थं पठनीयं? निपातनवशात् तत्र न स्तद्धिते इत्यस्य प्रवृत्तिः तत्र कुतः कार्यते? एवं खलु? यतोहि तत्र तु अन् इति प्रकृतिभावः एव न प्राप्तः। तर्हि प्रकृतिभावः एव न प्राप्तः, तर्हि कार्मस्ताच्छील्ये इत्यत्र कार्मः इति टिलोपार्थं निपातनं कर्तव्यम् इति इदं निपातनं व्यर्थं खलु भवति। एवं किल? परन्तु व्यर्थं नास्ति, व्यर्थं स ज्ञापयति। किं ज्ञापयति? यत् ताच्छीलिके अणेपि ताच्छीलिके अणप्रत्यये परतः अपि अणकार्यं भवति इति। नाम ताच्छीलिकः अणप्रत्ययः अत्र यद् वर्तते तादृशे अणप्रत्यये परतः अपि अणकार्यं भवति। अणकार्यं किं वर्तते? अन् इति वर्तते। अन् इत्यनेन किम् उच्यते? अणिपरतः प्रकृतिभावः, नाम अन् इत्यस्य लोपः, कर्मन् इत्यत्र विद्यमानस्य अन् इत्यस्य लोपः न भवतु इत्युच्यते। एवं खलु? तर्हि अन् इति तत्र अणप्रत्यये परतः अपि अन् इति प्रकृतिभावं प्राप्नोति इति सिद्धान्तः अत्र ज्ञापितः वर्तते कार्मस्ताच्छील्ये इति निपातनेन।
टिलोपनिपातनेन वा तथा अत एव णप्रत्यये परतः अपि यदा अन् इति प्रकृतिभावः अर्थात् टिलोपाभावः प्राप्यमाणः भवति तस्माद् रक्षणाय एव कार्मस्थाच्छील्ये इत्यत्र टिलोपः निपातितः। एवं खलु। तर्हि एतेन अयं विषयः ज्ञापितः अभूत् कः ताच्छीलिके णप्रत्यये परतः अपि अणकार्यं भवति इति भावः। तदेव व्याख्याता तदेव कथयति। अत्र अणिविहितस्य प्रकृतिभावस्य णप्रत्यये परतः प्रतिषेधात् ताच्छीलिके णप्रत्यये अणकार्यं विज्ञायते। नाम ताच्छीलिके णप्रत्यये परतः अपि अणकार्यं भवति इति। अणं निमित्तीकृत्य यत् कार्यं भवति तत् कार्यम् अणप्रत्यये ताच्छीलिके णप्रत्यये परतः अपि भवति इति भावः। एवं खलु। तत्र अत एव प्रकृते अपि तदेव कथयन्नस्ति अग्रे व्याख्याता। अतस्ताच्छीलिकणप्रत्ययान्तात् ताच्छीलिकणप्रत्ययान्तात् अणकार्यं ङी भवति इति भावः। अतः चुराशीलम् अस्याः इत्येतस्मिन्नर्थे छत्रादिभ्यो णः इत्यनेन णप्रत्ययः यः क्रियते सः णप्रत्ययः ताच्छीलिकः भवति। अतः तादृशेण प्रत्यये परतः चुरा इत्यत्र चुरा अ यस्य इत्यनेन आलोपः चुर अ तस्मात् तद् आदिवृद्धिः भवति चौर ङीपि सति चौरी इति रूपं भवति इति वक्ष्यति। किञ्च मध्ये एका पङ्क्तिः आगता खलु कार्म इति भवति एतदनन्तरं पूर्वं तत्र उक्तं खलु नाम नस्तद्धिते इति टिलोपे कार्म इति भवति इत्युक्तं खलु। कथयति इति तु अन् इति सूत्रेण अणि अन् प्रकृत्या स्यात् इत्यर्थकेन प्रकृतिभावः नैव न तु इत्युक्तम् इति तु इति न तु अन् इति सूत्रेण अणि अन् प्रकृत्या स्यात् इति अर्थकेन प्रकृतिभावः इति तदर्थः। नाम नस्तद्धिते इत्यनेन टिलोपः भवति तत्र अन् इत्यनेन सूत्रेण अणिपरतः प्रकृत्या स्यात् नाम प्रकृतिभावः यः उच्यते सः प्रकृतिभावः न भवति इति। कुतः कार्मस्ताच्छील्ये इति निपातनबलात् तत्र नस्तद्धिते इत्यस्य प्रवृत्तिः कार्यते इत्यर्थः। नाम टिलोपः भवति इति भावः नाम प्रकृतिभावः न भवति इति भावः तत्र शङ्क्यते। नाम अन् इति नाम अण इति प्रत्ययः एव परतः नास्ति यः अन् इति सूत्रस्य कृते अपेक्षितः तर्हि प्रकृतिभावस्य प्राप्तिरेव नास्ति। प्रकृतिभावस्य यदि प्राप्तिः नास्ति तर्हि तु नस्तद्धिते इत्यनेन टिलोपः भवितुम् अर्हति। नस्तद्धिते इत्यनेन टिलोपः भवितुम् अर्हति तर्हि कार्मस्थाच्छील्ये इत्यत्र टिलोपाभावार्थं किमर्थं निपातनं कर्तव्यम् इति चेत् ताच्छीलिकेणे अपि अणकार्यं भवति। ताच्छीलिकेणे प्रत्ययपरतः अपि अत्र अन् इति प्राप्तः प्रकृतिभावः तस्य बाधनाय कार्मस्थाच्छील्ये निपातनं कृतम् इति तद्धितेषु वयम् इतोपि विस्तरेण पठिष्यामः। परन्तु प्रकृते अपि इदम् अस्माभिः यथामति ज्ञेयं वर्तते। यद्यपि मूलेनोक्तं वर्तते परन्तु परिभाषा कुतः उत्पन्ना कस्य इदं वचनं केन इदं ज्ञापितम् इति चेत् सूत्रकारेण एव इदं वचनं ज्ञापितं वर्तते इति तत्र उच्यते। सम्यक्। अतः अणप्रत्ययः परतः अस्ति चेदपि अणकार्यम् अणं निमित्तीकृत्य यत् कार्यं तद् अणकार्यं किं तद् टिड्ढ अण् अण्णन्तात् यथा ङी भवति तद्वत् प्रकृते ण इति प्रत्ययान्तादपि ङी प्रत्ययः भवति इति विज्ञायते। तदेव कथयति अग्रे चौरी इति उक्तं चुराशीलम् अस्याः इति विग्रहः छत्रादित्वात् णः आदिवृद्धिः यस्येति च चौरशब्दात् ङीपि यस्य पुनः यस्य इति च चौर
इ इत्यवस्थायां पुनः यस्य च इति भवति। चौर् इत्यत्र रेफोत्तरवर्ती यः अकारः तस्य अकारस्य लोपः भवति। चौरी इति रूपं सिद्धं भवति इत्यर्थः। सम्यक् इति अयं कश्चन विशेषः अत्र सैद्धान्तिकः व्याख्यायां पठितः। अत्र ईषद्बुद्धिः यदि अस्माभिः कृता स्यात् तर्हि नूनमेव तत्र तद्धितप्रकरणे यदा कारमस्ताच्छील्ये इति विचारः आगमिष्यति तत्र अस्माकं सरलता भविष्यति। अस्तु, अग्रे वार्तिकं वर्तते। नै स्नै तत्र व्याख्याता इङ्गितं करोति। वार्तिकं मूले वर्तते नै स्नै कख्युंस्तरुणतलुनानामुपसङ्ख्यानम् इत्येव। सम्यक् तत्र नै स्नै कख्युंस्तरुणतलुनानाम् इति एकं पदं भवति षष्ठ्यन्तम्। उपसङ्ख्यानमिति प्रथमान्तं भवति। नै च स्नै च ईकक् च ख्युञ्च तरुणश्च तलुनश्च। नै स्नै कख्युंस्तरुणतरुणाः तेषां नै स्नै कख्युंस्तरुणतरुणानाम् एवं खलु। तत्र इतरेतरयोगद्वन्द्वसमासः वर्तते। उपसङ्ख्यानं वचनं कर्तव्यम् इति भावः। व्याख्याता कथयति नै स्नै ईकक् ख्युन् तरुण तलुन एतेषां ये विधौ वचनं कर्तव्यम् इत्यर्थः। कथयति नयादयश्चत्वारः प्रत्ययाः। नै स्नै ईकक् ख्युन् एते चत्वारः प्रत्ययाः वर्तन्ते, अतः तदन्तविधिः इति कथयति। तदन्तविधिः अत्र भवति। तदेव प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति भावः। अग्रे कथयति स्त्रैणी पौंस्नीति मूले स्नै नयः उदाहरणं प्रदत्तं। स्त्रैणी नयन्तात् ङीपः उदाहरणमिदं। पौंस्नि इति तु क्षन्तव्यः, सत्यं पौंस्नि इति तु स्नयन्तात् ङीपः उदाहरणं। व्याख्याता कथयति स्त्रीपुंसाभ्याम् इति नै स्नयौ। स्त्रीपुंसाभ्यां नै स्नयौ भवनात् इति। तत्र तदेव तद्धितेषु प्राग्दीव्यतीयेषु अर्थेषु तत्र स्त्री इति शब्दात् नै इति प्रत्ययः भवति। पुंस इति शब्दाच्च तत्र स्नै प्रत्ययः भवति, यथासङ्ख्यं भवति। तत्र बहवः अर्थाः वर्तन्ते, यथा तस्यापत्यम् इत्यादयः। स्त्रियः अपत्यं स्त्रैणः, पुंसः अपत्यं पौंस्नः, अथवा स्त्रीषु भवं स्त्रैणं, तदेव पुंसु भवं पौंस्नं, स्त्रीणां समूहः स्त्रैणम्। एतादृशाः अर्थाः वयं अस्माभिः अग्रे पठिष्यन्ते, अग्रे स्पष्टाः भविष्यन्ति। कथयति तत्र स्त्रीशब्दात् नै नाम नै इति प्रत्ययः एषः, न तु अव्ययम् इति स्मर्तव्यम्। एवं खलु। तर्हि का स्थितिः जायते? स्त्री नै नै इति प्रत्ययस्य न इति अवशिष्यते। कथयति आदिवृद्धिः नाम स्त्री इत्यत्र यः ईकारः वर्तते तस्य ईकारस्य स्थाने ऐ इति वृद्धिः भवति। का स्थितिः जायते? स्त्रै न। अग्रे कथयति णत्वं स्त्रैण। स्त्रैण इति एतस्मात् नाम नयन्तत्वं वर्तते इति कृत्वा तत्र ङीप् भवति। स्त्रैण ई णकारोत्तरवर्तीयः अकारः तस्य लोपः भवति। स्त्रैणी इति रूपं तत्र भवति। तदेव यस्येति चैत्यनेन स्त्रैण इत्यत्र अकारस्य लोपः इति उक्तमेव इति भवति। अग्रे कथयति पुंसशब्दात् स्नै। पुंसशब्दात् स्नै प्रत्ययः। इदानीं स्नयः उदाहरणमिदं, यतोहि नै मूले उक्तं खलु। द्वितीयः प्रत्ययः स्नै उक्तः।
अतः कथयति पुंसशब्दात् स्नै, अतः पुंस् स्नै इति भवति। स्नयः अपि स्न इति अवशिष्यते, एवं खलु। अतः पुंस् स्न। अग्रे कथयति आदिवृद्धिः। सम्यक्। पुंस् इत्यत्र यः उकारः वर्तते तस्य स्थाने औकारः भवति। पौंस् स्न कथयति ङीप्। आम्, ततः पूर्वमत्र एकं कार्यमितो विज्ञेयं। पौंस् इत्येतस्य सकारः यः वर्तते तस्य संयोगान्तस्य लोपः इत्यनेन लोपः भवति, यतोहि अनुस्वारसकारयोः संयोगः वर्तते, तत् स्मर्तव्यं। सम्यक्। अतः तत्र पुं इत्येव अवशिष्यते। पुनः स्नयः, स्नै इति यः प्रत्ययः वर्तते तस्य सकारः तत्र श्रुतः भवति। अतः पुं स्न, आदिवृद्धिः तु कृता एव, पौंस् न। सम्यक्। ततः ङीप् पौंस् न ई, यस्य इत्यनेन नकारोत्तरवर्तिनः लोपः, पौंस् नकारोत्तरवर्तिनः अकारस्य लोपः इत्यर्थः। अतः पौंस्न् ई, पौंस्नी इति रूपं तत्र सिद्धं भवति। सम्यक्। तर्हि नयन्तादपि स्नयन्तादपि स्त्रीत्वविवक्षायां तत्र ङीप् प्रत्ययः एतेन वार्तिकेन उच्यते। नाम एतेपि केचन प्रत्ययाः सन्ति, ते अपि सूत्रे पठनीयाः इति वार्तिककारस्य मतं भवति। समीचीनं। ततः इदानीम् ईकक् इति प्रत्ययः अस्ति मूले, अतः ईकगन्तादपि ङीप् भवति इति उदाहरणमधुना प्रस्तूयते। कथयति शक्तिः आयुधविशेषः। शक्तिः इति कस्यचित् आयुधस्य नाम वर्तते। सः आयुधः प्रहरणम् अस्याः इति विग्रहः, एवं विग्रहः क्रियते। तत्र वयं तद्धितेषु एकम् अर्थं पठिष्यामः, तदस्य प्रहरणम् इति। सम्यक्। कथयति शक्तियष्ट्योरीकक् इति। शक्ति अपि च यष्टि इति आभ्यां शब्दाभ्याम् ईकक् इति प्रत्ययः भवति। सम्यक्। कथयति आदिवृद्धिः। ईकक् इत्यस्य ईक इति अवशिष्यते। तर्हि का स्थितिः? शक्ति ईका। किति च इति एकं सूत्रमग्रे पठिष्यते, यतोहि ईकक् इति कित् वर्तते, आदिवृद्धिः भवति। शाक्ति नाम शकारात् परतः विद्यमानः यः अकारः, तस्य अकारस्य स्थाने आकारः भवति। अतः शाक्ति ईक। कथयति ङीप्। आं, तत्र शाक्ति ईक इति अस्ति खलु। तत्र यस्येति च इत्यनेन शाक्ति इत्यत्र विद्यमानस्य इकारस्य लोपः कर्तव्यः। अतः शाक्तीक इति लभ्यते। तदनन्तरं कथयति ङीप् नाम नैस्नैकक् इत्यादिवार्तिकेन ङीप् भवति। शाक्तीका ई। यस्येति च नाम एतेन ककारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। शाक्तीका, शाक्तीक् ई, शाक्तिकी। पुनः सुप्रत्ययः आयाति, ततः हल्ङ्यादिना तस्य लोपः भवति। शाक्तिकी इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः इदानीम् अग्रे ख्युन् प्रत्ययः वर्तते। तस्य ख्युन् प्रत्ययान्तस्य उदाहरणम् इदानीं प्रस्तूयते। तत्र उदाहरणम् अस्ति मूले आढ्यङ्करणी इति। अतः तस्य इदानीं वयं रूपसिद्धिं पश्यामः। व्याख्याता कथम् अग्रे वदन्नस्ति अथवा कुर्वन्नस्ति रूपसिद्धिं। कथयति अनाढ्यः आढ्यः क्रियते अनया, एवं विग्रहः क्रियते। सम्यक्। तत्र कथयति आढ्यसुभग एकं सूत्रं तृतीयाध्याये पठिष्यते। तृतीयाध्यायस्य अग्रे पठिष्यते। आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेषु च्वौ क्रियः करणे ख्युन् इति। कथयति
इत्यादिना ख्युन् नाम एतेन सूत्रेण तत्र ख्युन् इति प्रत्ययः भवति। सम्यक्। अतः तत्र किं भवति इति चेत् का स्थितिः जायते, आढ्य कृ ख्युन्, ख्युनः उ अवशिष्यते, ख्युनः यु अवशिष्यते। आढ्य कृ नाम आढ्य इति उपपदे सति कृ धातुः ख्युन्, आढ्य कृ यु कथयति। युवोः नाम योरनाकौ इति अनादेशः, एतेन यु स्थाने अन् इति अन इति आदेशः भवति। का स्थितिः जायते, आढ्य कृ अन, धातोः गुणः भवति, ऋ स्थाने अर् इति भवति। आढ्य कर् अन, आढ्यकरण इति आगतम्, अणत्वञ्च भवति नकारस्य। अग्रे कथयति अरुर्द्विषजदन्तस्य मुम् इति एकं सूत्रम् अग्रे पठिष्यते। इति मुम् नाम आढ्य इत्येतस्य मुमागमः भवति, मित्वात् अन्तावयवः भवति। मुम् इत्यस्य मु इति अवशिष्यते। अतः आढ्य मु करण, तदेव णत्वम् उक्तवानेव, मया पूर्वमुक्तं, परन्तु प्रक्रियानुरोधेन अधुनैव वस्तुतः कर्तव्यः मुम् इत्यादिकं सर्वं कृत्वा। अतः आढ्यं मकारः अस्ति खलु, यः मुमागमेन लब्धः, तस्य अनुस्वारः भवति, परसवर्णत्वं जायते, ङकारेण तत्र मध्ये श्रूयते। अतः आढ्यङ्करण एतस्मात् ङीप् भवति। कुतः, नै स्नैकख्युन्, यतोहि ख्युन् प्रत्ययः अत्र अन्ते वर्तते, आढ्य सुभग इत्यादिना यः विहितः, अतः ख्युन्नन्तत्वात् ङीप् अत्र भवति। आढ्यङ्करण इ अग्रे कथयति यस्येति च, एतेन तत्र णकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। आढ्यङ्करण इ, आढ्यङ्करणी इति तत्र रूपम् इदं सिद्धं भवति। सुप्रत्ययः भवति, तस्य हल्ज्ञानेन लोपः भवति। आढ्यङ्करणी इति सिद्धं भवति। सम्यक्। ततः इदानीम् एते तु प्रत्ययाः आसन्। एतदन्तेभ्यः प्रत्ययेभ्यः ङीप् भवति। तस्य उदाहरणानि च क्रमशः अस्माभिः स्त्रैणी, पौंस्नी, शाक्तिकी, आढ्यङ्करणी इत्यादीनि दृष्टानि। अधुना तत्र अग्रे तरुणादयः ये शब्दाः वर्तन्ते तेषाम् उदाहरणानि अपि वर्तन्ते। नैव शब्दद्वयमेव वर्तते खलु, तरुण तलुन, तावदेव। पश्यामः। व्याख्याता कथयति यद्यपि अनयोः वयसि प्रथमे इत्येव ङीप् सिद्धः, तथापि गौरादिषु पाठात् ङीषि प्राप्ते इदं वचनम्। गौरादिगणे अपि एतत् पाठद्वयं एतत् शब्दद्वयं पठ्यते। तथा चेत् ङीष् एव स्यात्, ङीप् न स्यात्। इष्टस्तु ङीप् अपि, अतः कृत्वा अत्र पठितौ एतौ द्वौ शब्दौ। अतः तरुणशब्दात् स्त्रीत्वविवक्षायां ङीपि सति तरुणी इति रूपं भवति। ततश्च तलुन इति शब्दादपि स्त्रीत्वविवक्षायां तत्र तलुनी इति रूपं भवति। तत्र युवतिः इत्येव अर्थः भवति उभयशब्दद्वयस्यापि। व्याख्याता कथयति गौरादिपाठात् ङीषि स्वरे विशेषः इति भावः। ङीषि सति तत्र स्वरे विशेषः भवति। ङीपि सति ङीपः पित्वात् पित्स्वरः प्राप्यते, ङीषि सति तत्र षित्वात् षित्स्वरविशेषः प्राप्तः भवति अथवा विहितः भवति। तच्च स्वरप्रकरणे अस्माभिः विस्तरेण स्पष्टीकरिष्यते पश्चात्। अस्तु। ततः इति एतावान् विशेषः अस्मिन् वार्तिके अस्माभिः पठितः। अधुना अग्रे तद्धितसम्बद्धम् एकं रूपं साधनीयं वर्तते गार्गी। तत्र व्यवस्था वक्ष्यते। तस्याः तत्र का व्यवस्था भवितुम् अर्हति तदर्थम् अग्रे सूत्रं पठ्यमानं वर्तते। सूत्रं च वर्तते एवं यञश्च इति।
तत्र यञः इति एकं पदं भवति, च इति च अपरं पदं भवति। यञः इति पञ्चमी विभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति। तत्र आहत्य द्वे पदे अस्मिन् सूत्रे भवतः व्याख्याता किं कथयति, ञञः इति प्रत्ययत्वात् तदन्तग्रहणं। ञञ् इति प्रत्ययः वर्तते, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, एवं खलु। कथयति ऋन्नेभ्यो ङीप् इत्यतः ङीप् इत्यनुवर्तते, स्त्रियाम् इत्यधिकृतं तदाह। अपि च अन्येपि अधिकाराः अत्र स्मर्तव्याः। अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अत्र स्मर्तव्यं। कथयति ञञन्तादिति सूत्रार्थः द्रष्टव्यः। किं कथयति, ञञन्तात् स्त्रियां ङीप् स्यात्। यञन्तं यत् प्रातिपदिकं तस्मात् स्त्रियां ङीप् प्रत्ययः भवति इति। सम्यक्। अयं च ञञ् तदेव तद्धितप्रत्ययः भवति, अचिरेण तद्विषये अत्र श्रोष्यते। कथयति यद्यपि टिड्ढाणे इति पूर्वसूत्रे एव ञञ् ग्रहणं कर्तुम् उचितम्, एवं खलु। तत्र तावन्तः प्रत्ययाः पठिताः, तत्रैव ञञ् इत्यपि पठतु एकं। तथापि प्राचां स्फतद्धितः इत्युत्तरसूत्रे, नाम इतः अग्रे यत् सूत्रं वर्तते, ञञः एव अनुवृत्तये पृथक् सूत्रमिति भावः। तत्र ञञ् एव अपेक्षितः। यदि प्राक्तनसूत्रे पठ्येत तर्हि सर्वस्यापि प्रत्ययस्य अनुवर्तनं प्राचां स्फतद्धिते इत्यत्र स्यात्। तन्मा भूत्, ञञ् एव तत्र अपेक्षितः इति कृत्वा इदं सूत्रं पृथक्तया आरब्धम्। सम्यक्। कथयति अकारलोपे कृते, नाम क्व अकारलोपः, कस्मिन् विषये इदमुच्यमानं वर्तते इति चेत् गार्गी इति साधयिष्यमाणस्य उदाहरणस्य आरम्भः इतः अवगन्तव्यः इति भावः। कथयति गार्गी इत्युदाहरणं वक्ष्यति। सम्यक्। गर्गस्य अपत्यं स्त्री इत्यर्थे गर्गादिभ्यो ञञ् इति यञ्, एतेन सूत्रेण ञञ् इति प्रत्ययः भवति। समीचीनं। का स्थितिः जायते, गर्ग ञञ्। अग्रे उच्यते आदिवृद्धिः। गर्ग इत्यत्र गकारात् परतः यः अकारः वर्तते तस्य स्थाने आकारः भवति। केन? तद्धितेषु चामादेः। सम्यक्। यस्येति च इति गकारात् अकारस्य लोपः इति। सम्यक्। अतः तद्विषये कथयन् अस्ति, अकारलोपे कृते इति। अतः का स्थितिः जाता, गार्ग य गार्ग्य इति शब्दः लब्धः। तत्र कथयति गार्ग्यशब्दात् ङीपि, गार्ग्य एतस्मात् शब्दात् ङी प्रत्ययः भवति। केन? ञञश्च इत्यनेन। कुतः? यतोहि गार्ग्य इत्येतस्य ञञन्तत्वं वर्तते, नाम ञञ् प्रत्ययः तस्य अन्ते वर्तते। अतः कथयति हलस्तद्धितस्य इति यकारलोपात् परत्वात्, नाम हलस्तद्धितस्य इत्यनेन यकारलोपः वक्ष्यते अग्रे। परत्वात् यस्येति च इति यकारात् अकारस्य लोपे कृते, नाम यस्येति च इत्यनेन गार्ग्य इ इत्यवस्थायां यकारात् परतः यः अकारः वर्तते तस्य लोपः क्रियते। लोपे कृते सति प्रक्रिया वक्ष्यते इत्यर्थः। नाम प्रक्रियां कथयिष्यामः इति अर्थः वर्तते अकारलोपे कृते इत्येतस्य। तर्हि गार्ग्य इ इत्यवस्थायाम् अकारलोपविषये कथयन् अस्ति। इतः पूर्वमपि सकृत् अकारलोपः प्रवृत्तः खलु, यदा गर्गशब्दात् य इति प्रत्ययः वर्तते, तत्रापि यस्येति च इत्यनेन एव गर्ग य, गार्ग य, य अर्थात् यञ्, यश्च गर्गादिभ्यो यञ् इत्यनेन विहितः। गार्ग्य इति शब्दात् यदा
नीप् विहितः तदा अपि अकारलोपे सति अग्रे प्रक्रिया वक्ष्यते इति मूले अकारलोपे कृते इत्येतस्य अर्थः। सम्यक् इति एतावद् उक्त्वा ततः परं सूत्रम् आरभते। षष्ठं सूत्रं भवति। सूत्रं वर्तते एवं हलस्तद्धितस्य इति। तत्र सूत्रे हलः इति एकं पदं भवति। पदमिदं पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। तदेव कथयति व्याख्याता। हल इति दिग्योगे पञ्चमी, परस्य इत्यध्याहार्यं। दिग्योगे पञ्चमी नाम तदेव अग्रे पठिष्यते अस्माभिः। अन्यारादितरर्थे दिक्शब्दान् चूत्रपदाजा हि युक्ते। अतः तेन अत्र पञ्चमी अवगन्तव्या। सम्यक्। ततश्च तदेव तस्मादित्युत्तरस्य इति परिभाषया तदेव परस्य इति अर्थः लभ्यते खलु। अग्रे कथयति यस्येति च इति सूत्रात् इति इत्यनुवर्तते। सूर्यतिष्यागस्त्यमत्स्यानां यलोपः इत्यतः उपधायाः इति य इति षष्ठ्यन्तं च अनुवर्तते। सूर्यतिष्यागस्त्यमत्स्यानां य उपधायाः इत्यस्य खलु सूत्रम्। आं, लोपः तत्र नास्ति। अस्तु। ढेलोपोकद्रुवाः इत्यतः लोपः इति च एवं लोपः इति तु ढेलोपोकद्रुवाः इत्यतः अनुवर्तते। सम्यक्। तदा हलः परस्य इति तत्र सूत्रार्थः द्रष्टव्यः। अपि च अस्माकं सविधे स्थितिः का अस्ति? गार्ग्य इ इति स्थितिः वर्तते। सूत्रार्थं पश्यामः। हलः परस्य तद्धितयकारोपधाभूतस्य। हलः परतः यः तद्धितः प्रत्ययः वर्तते तस्य यकारोपधाभूतः यः वर्तते, नाम तस्य यः यकारः वर्तते उपधाभूतः, तस्य लोपः स्यात् कदा? ईति परे। नाम ईकारः यदा परतः भवति तदा। अत्र अस्माभिः ङीप् विहितः एव वर्तते। ङीपः सकाशात् लब्धः, ई इति परतः अस्ति एव। सम्यक्। तत्र परन्तु एषः यकारः उपधाभूतः अपेक्षितः इत्यपि अस्ति। कथम् उपधाभूतः अयं लभ्येत? अलोन्त्यात् पूर्व उपधा इत्युच्यते खलु। अत्र तु अन्त्यः यः अल् तस्य तु अस्माभिः लोपः कृतः वा न वा? तस्य तु अस्माभिः लोपः कृतः। अतः कथमत्र उपधायाम् अकारः लभ्यते इति चेत् तत्र केचन विचाराः व्याख्यात्रा उच्यन्ते। कथयति अकारलोपात् प्रागेव यकारलोपः न सम्भवति। नाम आदौ यकारलोपं कुर्मः, तदनन्तरं यस्येति चेत्यनेन अकारलोपं कुर्मः इति न भवति। कुतः? अकारे सति यकारस्य ईकारपरकत्वाभावात् इति कारणमस्ति तत्र। नाम अकारः यदि अस्ति तत्र तदा तु ईकारः परतः न लभ्यते, अकारेण व्यवधानं भवति खलु। अकारेण व्यवधानं भवति चेत् यस्य क्षन्तव्यः हलस्तद्धितस्य इत्यस्य प्रवृत्तिरेव न भवति। तस्य प्रवृत्तिः यदि न भवति तर्हि अकारलोपः कथं वा लुप्येत? परन्तु अपरापि समस्या उत्पन्ना। उपधाभूतः अयं यकारः अपेक्षितः, तस्य तु अकारस्य तु लोपः कृतः। लोपे सति अलोन्त्यात् पूर्व उपधा इत्यस्य अप्रवृत्त्या कथम् उपधात्वं यकारस्य स्यात्? तदेव अग्रे कथयति। किं ननु कृते अकारलोपे कथं यकारस्य उपधात्वम् इति। एवं खलु। अकारलोपे सति यकारस्य उपधात्वं कथमत्र वर्तते वा न वा? तदेव कथयति। न च अल्लोपस्य स्थाने वक्तुं शक्यं। नाम अत्र कोऽपि वदेत् प्रकृते अचः परस्मिन् पूर्वविधौ इत्यनेन यः अकारः लुप्तः तस्य स्थानिवद्भावः भवतु। कुतः? यलोपविधौ तन्निषेधात्। नाम
तदेव नपदान्तद्विर्वचनवरे यलोप इत्युक्तं खलु तत्र अजः परस्मिन् पूर्वविधौ इति न प्रवर्तते इति स्थानिवद्भावेनापि अत्र अकारः मध्ये न लभ्यते कथयति न च इति चेत् न तथा न शङ्कनीयं कथयति यलोपे कर्तव्ये अल्लोपस्य आभीयत्वेन असिद्धतया नाम यलोपे कर्तव्ये नाम यलोपः यदा क्रियते केन हलस्तद्धितस्य अल्लोपस्य अर्थात् यस्येति च इत्येतस्य आभीयत्वेन असिद्धतया आभीयत्वं नाम पूर्वत्रासिद्धम् इति अग्रे पठिष्यते समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् इत्युच्यते नाम तत् नाम तद् आभीयं सिद्धं स्यात् प्रथमं प्राप्तम् आभीयम् असिद्धं भवति एवं खलु एतद् असिद्धवदत्राभात् इत्यत्र स्फुटीभविष्यति अधुनैव यदि अधिका जिज्ञासा अस्ति तर्हि तत् सूत्रम् ईषत् पठितुं शक्यते आभीयञ्च नाम तदेव तत्र असिद्धवदत्राभात् इत्यतः आरभ्य षष्ठाध्यायस्य चतुर्थे पादे ततः आरभ्य पादान्तं नाम तस्य पादस्य समाप्तिं यावत् यः भागः वर्तते अष्टाध्याय्याः सः भागः आभीयम् इत्युच्यते तत्र यानि सूत्राणि सन्ति तानि यथः असिद्धानि भवन्ति तत्र समानाश्रये तस्मिन् कर्तव्ये नाम तस्मिन् आभीये कर्तव्ये अत्र यस्येति च इत्यपि आभीयं वर्तते किञ्च हलस्तद्धितस्य इत्यपि आभीयं वर्तते अतः अल्लोपस्य आभीयत्वेन असिद्धतया यकारस्य उपधात्वसम्भवः नाम यकारः यः वर्तते तस्य उपधात्वं सम्भवति नाम अल्लोपस्य असिद्धत्वं नाम हलस्तद्धितस्य इत्यस्य आभीयस्य दृष्टौ यस्येति च इति यद् अन्यद् आभीयं वर्तते तस्य असिद्धत्वं वर्तते अतः असिद्धत्वात् सः तत्र अकारं पश्यति चेत् उपधायां यकारः अपि लभ्यते यकारः लभ्यते चेत् एतेन लोपः भवति एवं खलु तदेव कथयति उपधाग्रहण अननुवृत्तौ तु नाम अत्र उपधाग्रहणमेव मास्तु भोः किमर्थमेतावत् असिद्धवदत्राभादित्येतस्य आश्रयणम् इति पूर्वपक्षिणा उच्यते तथा वक्तुं न शक्यते किं कथयति उपधाग्रहण अननुवृत्तौ तु अल्लोपस्य असिद्धत्वात् अल्लोपः यः वर्तते तस्य असिद्धत्वात् केन असिद्धवदत्राभात् इत्यनेन यकारस्य ईकारपरकत्वाभावात् नाम यकारात् परतः ईकारः न लभ्यते लोपो न स्यात् नाम लोपः न भवेदेव कथयति यदा तु सूत्रारम्भसामर्थ्याद् एव अकारव्यवधानेऽपि यकारस्य लोपः सम्भवति इत्युच्यते तदा उपधाग्रहणानुवृत्तिर्मास्तु एवं खलु नाम सूत्रारम्भसामर्थ्यादेव अत्र अकारव्यवधानं सह्यं वर्तते प्रचलति तद् अकारव्यवधाने सति नाम यकार ईकारयोर्मध्ये अकारव्यवधाने सत्यपि अत्र लोपः भवितुमर्हति इति सूत्रारम्भसामर्थ्यात् इति उच्यते तदा उपधाग्रहणस्य अनुवृत्तेः अपेक्षा नास्ति इति पक्षद्वयमपि अत्र वर्तते इति भावः सम्यक् अतः एषः कश्चन सैद्धान्तिकः अत्र विषयः सूक्ष्मेण चिन्तनेन अवगन्तुं शक्यः समीचीनम् आं तर्हि किमायातं यकारस्य लोपः जातः किमवशिष्टं गार्ग् गार्गी इति भवति ततश्च सुप्रत्ययः भवति हल्ङ्यादिना तस्य लोपः भवति गार्गी इति रूपं सिद्धं भवति नदी शब्दवत् रूपाणि भवन्ति गार्गी गार्ग्यौ गार्ग्यः इत्येवं रीत्या सम्यक् अग्रे कथयति इह गोत्रञ्च चरणैः सह इति जातित्वे अपि जातेरस्त्रीविषयात् इति ङीष्ण योपधत्वात् इति जातेरस्त्रीविषयादयोपधात् इत्युच्यते अग्रे नाम अत्र जातित्वमस्ति तथापि जातेरस्त्रीविषयादयोपधः तत्र तेन ङीष् भवितुं नार्हति कुतः तत्र अयोपधादेव ङीष् इत्युच्यते जातेरस्त्रीविषयात् अयोपधात् नाम उपधायां यकारः नापेक्षितः
अतः जातित्वमस्ति चेदपि जातिलक्षणः ङीष् न प्रवर्तते तस्मिन् जातिलक्षणे जातिलक्षणङीषविधायके सूत्रे अयोपदात् इति निषेधसामर्थ्यात् इति भावः तच्च सूत्रम् अनुपदमेव अग्रे पठिष्यते सम्यक् इदानीम् अत्र अग्रे किञ्चन वार्तिकं वर्तते तद् वार्तिकम् अस्माभिः पठनीयं वर्तते व्याख्याता वार्तिकं प्रति इङ्गितं करोति कथयति अनपत्याधिकारेति मूले उक्तम् अनपत्याधिकारस्थान्नङीप् इत्युच्यते कथयति तस्यापत्यम् इति अपत्याधिकारविहित नाम अस्य वार्तिकस्य अर्थं कथयन् अस्ति अस्तु अर्थादपि पूर्वं पदच्छेदं पश्यामः अनपत्याधिकारस्थात् इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनं भवति न इति अव्ययपदं भवति ङीप् इति प्रथमान्तं भवति तत्र न अपत्यम् अनपत्यम् अनपत्यस्य अधिकारः अनपत्याधिकारः अनपत्याधिकारे तिष्ठति इति अनपत्याधिकारस्थं तस्मात् अनपत्याधिकारस्थात् तर्हि प्रकृते नै तत्पुरुषषष्ठी तत्पुरुषगर्भ उपपदसमासः वर्तते समीचीनं ततः अग्रे कथयति तस्यापत्यं नाम वार्तिकस्य अर्थः उच्यते तस्यापत्यम् इति अपत्याधिकारविहितभिन्नयञन्तात् ञञ् सम्बध्यते यतोहि यञश्च इत्यत्र पठितम् इदं वार्तिकं नाम तस्यापत्यम् इत्यपत्याधिकारविहितभिन्नयञन्तात् नाम तस्यापत्यमिति अधिकारः तद्धितेषु अग्रे पठिष्यते तत्र तस्मिन् अधिकारे पठितः यः यञ् यथा गर्गादिभ्यो यञ् तस्मादेव ङीप् यदि तस्मात् अधिकारात् बहिः ञञ् प्रत्ययः पठितः वर्तते तादृशयञन्तात् तु ङीप् न भवति तत्र तु टावेव भवति इति अर्थः सम्यक् तस्यापत्यमित्यस्य अधिकारस्य कः परिधिः तत्सर्वं वयम् अनुपदमेव तद्धितेषु ज्ञास्यामः अस्तु कथयति द्वैप्येति द्वीपे भवा द्वैप्या इत्युच्यते कथयति द्वीपे भवा इति विग्रहे द्वीपादनुसमुद्रञ् इति यञ् द्वीपशब्दात् ञञ् इति प्रत्ययो भवति अतः द्वीप या आदिवृद्धिः ईकारस्य स्थाने ऐकारः भवति द्वैप या यस्येति च इत्यनेन द्वैप इत्यत्र पकारोत्तरवर्तिनः अकारस्य लोपः भवति द्वैप या द्वैप्या टाप् भवति स्त्रीत्वविवक्षायां द्वैप्या तर्हि द्वीपे या भवा सा द्वैप्या इति भवति अन्यथा द्वैपी इति अनिष्टं भवति स्म कथयति सवर्णदीर्घः कथयति अस्य यञः नाम अत्र द्वीपादनुसमुद्रञ् इत्यनेन यः यञ् विहितः तस्य यञः अपत्याधिकारविहितत्वाभावात् नाम अपत्याधिकारे अयं यञ् न विहितः इति कारणात् न ङीप् इति भावः न ङीप् न भवति इत्युच्यते सम्यक् कथयति अग्रे ननु अनपत्यान्नङीप् इत्येतावता एव द्वैप्या इत्यत्र अतिप्रसङ्गनिरासात् अधिकारग्रहणं किमर्थम् एवं खलु अधिकारग्रहणं कृत्वा वृथा गौरवं कुतः वार्तिके अतः अनपत्यान्नङीप् इत्येव उच्यताम् परन्तु तत्र वार्तिककृता अपि किमपि इष्टं वर्तते विवक्षितं वर्तते इत्यतः आह किमाह अधिकारग्रहणात् मूले उक्तम् अधिकारग्रहणात् नेह देवस्यापत्यं दैव्या
एवं खलु देवाज्ञयम् इति हि यं प्राग्दीव्यति यः न तु अपत्याधिकारपठितः इत्यस्ति। पश्यन्तु, तत्र आदौ तावत् यः सिद्धान्तः अत्र उच्यमानः वर्तते तस्य विषये ज्ञेयं। तस्य विषये ज्ञातुं तत्र किञ्चित् अपत्याधिकारपरिधिः अत्र ज्ञेयः एव भवति। मया पूर्वमुक्तं तद्धितेषु द्रक्ष्यामः इति। अस्तु, तत्रापि द्रक्ष्यामः, परन्तु अत्र अधिकारग्रहणं कृत्वा यः सिद्धान्तः प्रतिपादितः वर्तते तस्य अवगमनाय अस्माभिः तत्र नाम अपत्याधिकारः आदौ स्पष्टतया ज्ञेयः। तस्यापत्यम् इति सूत्रं चतुर्थाध्यायस्य प्रथमस्य पादस्य 92तमं सूत्रं वर्तते। कथितं सूत्रं 92तमं सूत्रं। सम्यक्। ततः आरभ्य पादान्तं यावत्, नाम चतुर्थाध्यायस्य प्रथमपादस्य 670-तमं सूत्रं यावत् अपत्याधिकारः अन्तर्भवति। नाम इदं क्षेत्रम् अपत्याधिकारस्य वर्तते। सम्यक्। तर्हि अधिकारग्रहणेन किम् अत्र ज्ञाप्यते इति चेत् मूले उक्तम् अधिकारग्रहणान् नाम तद्धितेषु एवं भवति। अपत्यार्थे विहितः प्रत्ययः कदाचित् तस्यापत्यं नाम अपत्याधिकारे नापि भवति, अपत्याधिकारे भवेदेव इति न भवति। तद् वयम् अत्र द्रक्ष्यामः। परन्तु इतः अग्रे सिद्धान्तस्य ज्ञानाय सुष्ठुतया आदौ तस्यापत्यमिति मया अधिकारः यः उक्तः 4192तः आरभ्य 4176 यावत् अयम् अधिकारः भवति इति योऽयं विषयः मया उक्तः सः बुद्धौ स्थापनीयः। समीचीनं। तर्हि तत्र उच्यते नाम अधिकारग्रहणात् न इह व्याख्यातः कथयति, इह नेति शेषः कथयति। देवस्य अपत्यमिति विग्रहे देवाज्ञयम् इति ञञ, देवात् ञञञम् इति अस्ति। इदं वार्तिकम् अस्ति। इदं च वार्तिकं तत्र दित्यपत्युत्तरपदाण्यः इत्यत्र पठितम्। दित्यपत्युत्तरपदाण्यः इति च यत् सूत्रं तत्सूत्रं चतुर्थाध्यायस्य प्रथमपादस्य 85तमं सूत्रं। कथितं सूत्रं 85तमं सूत्रम्। अपत्याधिकारः कुतः आरब्धः? 92तमात् सूत्रात् आरब्धः। तर्हि इदं देवाज्ञयौ इति वार्तिकं नाम अस्य स्थानम् अष्टाध्याय्यां तत्रैव परिगणनीयं। यत् सूत्रे इदं वार्तिकं पठितम्। इदं वार्तिकं क्व पठितं? दित्यपत्युत्तरपदाण्यः इति सूत्रे पठितं। तत् सूत्रं क्व अस्ति इति चेत् तस्मिन्नेव पादे 85तमं सूत्रं वर्तते। तस्यापत्यं ततः अग्रे अस्ति इत्युक्तमेव। अर्थात् अपत्याधिकारः यतः आरब्धः तस्मिन् अधिकारे अयं यञ् न भवति। परन्तु विशेषः एषः, अयं यञ् अपत्याधिकारे अपि भवति। अयं यञ् अपत्याधिकारे अपि भवति। तत् कथं भवति? तत् वयं तद्धितेषु प्राग्दीव्यतोण् इत्यादीन् अधिकारान् पठन्तः इतोपि स्फुटतया ज्ञास्यामः। सम्यक्। अतः तत्र इतोपि विषयस्य स्पष्टता भविष्यति।
अत्र वक्तव्यम् इतोपि अस्ति। अतः अत्र आरब्धः यः विचारः तं बुद्धौ स्थापयन्तः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 17 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।